अथरमा भुवनेशि मनोभवैः त्रिपुटसंज्ञकमन्त्रमुदीरितं सकलवर्गफलप्रिय यशस्करं सकलवर्गफलाप्तियशस्करं जगति रञ्जनदं कविताकर अस्य फलान्तरं सकलवर्गफलाप्तियशस्करं धर्मार्थकाममोक्षाणां दायकोऽयं मन्त्रः जगति रञ्जनदं रञ्जनम् अतीव रमणीयम् आकृतिः मनोहराकृतिः भवति। अस्य मन्त्रस्य उपासकस्य कवितामपि करोति। कविता काव्यशक्तिः स्फुरति। बीजैस्त्रिभिः द्विरुक्तैः कुर्यादङ्गानि साधकः तु स्पष्टं क्लीं अंगुष्ठाभ्यां ह्रीं क्लीं मध्यमाभ्यां पुनः ऐं श्रीमंगुष्ठाभ्याम अनामिकाभ्याम ह्रीं करिणीभ्यां क्लीं करदृष्टाभ्याम एवमेव हृदयान्यासः अपि क्रियते। पूर्वतरे तरयोर्वा द्वयोरप्येकं तदङ्गयोः प्रभजेत अर्थात् नवकनकभासुरो भासुरो वीचि उर्वी विरचित मणिकुट्टमे कल्पतरौ सकल्पतरौ रत्न वरबद्ध सिंहासन निहित सरोवरैः समासी। अत्र भगवत्याः ध्यानं किं वर्तते? नवकनकभासुरोः उर्वी पृथिवी यत्र नवकनक अर्थात् सुवर्णसदृशी सुवर्णकुट्टिमेन निर्मिता पृथिवी वर्तते। तस्य उपरि मणिकुट्टमं मणि इत्यस्य अस्य यथा इदानीं भवति किं फ्लोरिङ्ग् इति नामधेयः तद्वद् मणिद्वीपे मणीनां तत्र कुट्टिम निर्मितं तस्य उपरि कल्पतरुः कल्पः कल्पतरुः वर्तते। कल्पतरोरुपरि रत्नसिंहासनं उपरि तस्य उपरि सरोवरः अर्थात् कमलपुष्पं तस्य पुष्पस्य कर्णिकायां भवति समासीनु। ईदृशी आबत्तरत्नमुकुटां मणिकुण्डलोत्यर केयूरकौर्मि रसना वयनोपुराढ्यम्। रत्नमुकुटेन अलङ्कृत उत्तमाङ्गा मणिकुण्डलेभ्यः सा विराजमाना वर्तते। केयूर इति भुजा इति चतुष्टये दोर्भिः भुजयोः केयूरेण अलङ्कृता भुजयुगम् अलङ्कृतं भुजयुगम् और ऊर्मी रसना ऊर्मिकावली वलयावली तत्र मणिबन्धे निबध्यते मणिबन्धानाम् आभरणविशेष ऊर्मिकावली। रसना ये कटिदेशे निबध्यते। रसना वय नूपुराढ्यं पादयोः गुल्फयोः नूपुरं धारयति ध्यायेद् धृतां च युगपाशवराङ्कुशेक्षु। ये चतुर्भुजा वर्तते यद्वा षड्भुजा त्रिकुटा यद्वा अस्य अस्य मन्त्रस्य अधिष्ठात्री षड्भुजा वर्तते। त्रिपुटा मन्त्रस्य अधिष्ठात्री षड्भुजा हस्तेभ्यः सा अब्जयुगं कमलयुगलं पाशं वरः अंकुशः अंकुशं धारयति सपुष्पविशिखान् और पुंडरीक्षु चापम और पुष्पमाणां धारयति नवहेमवर्ण और नवहेमवर्ण तत् कांचन सदृशी सुवर्णवर्ण भगवती वर्तते। चामर मुकुर समुद्गत तांबूल करंगवाहिनीभिश्च दूतीभिः समभिवृतां पश्यन्तीं साधकं प्रसन्नदृशा। चामरः ये तत्र चामरैः वीज्यमाना समुद्ग तांबूलं मुद्गफलं मुद्ग इति मोङ् इत्यनेन तांबूल मुकुर दर्पणं समुद्गतांबूल करंगवाहिनीभिश्च करङ्कः मन्ये कङ्कतिका भगवत्याः परितः सहचर्याः भवन्ति। ताभिः हृदये स्वहस्तेभ्यः चामरवाहिनी करङ्क यद्वा टङ्क छत्र इत्यादि वाहिनीभ्यः करङ्क यद्वा आयुधविशेषः कश्चित् भवति
एकेन द्विभिः बीजनं चामरयुगले बीज्यते, एकयां दर्पणं धार्यते, अपरयां मोदकताम्बूल इत्यादि हस्तेन अपरा सेविका दासी वर्तते, अन्या करङ्कवाहिनी अथवा करङ्कम् आरूढाः, ताभिः घोटकादि आरूढ, ताभिः परिवृता, दूतीभिः समभिवृतां पश्यन्तीं साधकम्, और साधकम् ये अस्य त्रिपुटा मन्त्रस्य साधकम् प्रसन्नवदनः, अतीव कृपापूर्वकं तं साधकम् अवलोकयन्तीं प्रसन्नदृशा भगवतीं कर्णकमलस्य कर्णिकायां सिंहासनोपरि उपविष्टां ध्यायेत्। लोकेश्वरीमिति विचिन्त्य जपे च मंत्रम आदित्य लक्षमत मंत्रितमो जपान्ते। लोकेश्वरीम इति विचिन्त्य, लोकानां भुवनेश्वरी भुवनेश्वरी बुद्ध्या तत्र मंत्रस्य प्रतिपाद्यायाः चिन्तनं कुर्वन् आदित्य 12 लक्ष मंत्रस्य जपः कुर्यात्। तो ये मंत्रितमो जपान्ते, जपस्य अन्ते श्रीराजवृक्ष समिधां राजवार्तानां, ये राजवृक्ष नाम श्रीराजवृक्षः श्रीवृक्ष बिल्वस्यैव तावत् श्रीवृक्ष श्रीराज इति राज श्रियं विशिंशति। श्रीराजवृक्षः बिल्ववृक्षेण मंत्रितमो योगतमः जपान्ते, अनेन जपं कुर्यात्। श्रीराजवृक्षसमिधां सजवार्तमानां तावत् सहस्र समितं मधुरैर्जुहोतु। राजवृक्षसमिधः और सजव आर्त ऋतु पुष्पाणां सह एकसहस्रवारं त्रिमधुरेण होमं कुर्यात्। दशांश इति होमं कुर्यात्। दशांशं पुनेत्, जुहुयात्। तदनन्तरं श्रीवृक्षं समिदादि विष्णुहोमे मंत्रस्य श्रीबीजाद्यादित्वात्, तत्र श्रीबीजं श्रीवृक्ष प्रायशः बिल्ववृक्षस्यैव तावत् पर्यायः भवति। तथापि अवलोक्यते। श्रीराजवृक्षसमिधां सजवार्तवानां आर्तवानां तावत् सहस्रमविधं मधुरैर्जुहोति। अंगैर्लक्ष्मीर्हरिगिरिसुता सर्वरत्यङ्गजाते, षट्कोणस्ते निधियुगयुगतैः, निधि योषितरूपैर्बहिर्वयजेत् लोकपालैस्ते। षट्कोणे निधि युगयुते, निधि शंखनिधि पद्मनिधि इत्यादि युक्ता बहिमातृभिश्च ब्राह्म्यादि मातृताभिः परिवेष्टितां भगवतीम् आराधयेत्, अर्चयेत्। योषितरूपैर्बहिरपि तय्यजेत् लोकपालैस्तदेत्। ये सर्वे मातृकाः योषितरूपेण चिन्तनीय। यद्वा योषितरूपैः लोकपालाः अपि, इन्द्रादयः अपि योषितरूपं धृत्वा तत्र स्थिताः। एवं कृत्वा लोकपालानाम् इन्द्रादीनामपि यजनं कुर्यात्। प्रोक्तं देव्या अपि सुरगणैः पूजनीयं विधानं, लक्ष्मी गौरी मनसि क्षयबीजानि कृत्वा कलाया, ताम्बाबिन्दौ तमपि गगने तच्च सिन्दूरवर्णं, स्मृत्वा बुद्ध्वा भुवनमखिलं तन्मयत्वेन मन्त्री। अस्य चिन्तनं कथं क्रियते? पूर्वं देव्या अभिसुरगणैः पूजनीयं विधानम्। आदौ एतेषां देव्याः पूजनं विधाय तदनन्तरम् अंगदेवतानां सुरगणानां
पूजनं कृत्वा देवताविधानम् अङ्गैः नाम अङ्गदेवता विष्णुः, लक्ष्मी और गिरिजा और शिवः इत्यादीनाम् अङ्गैः लक्ष्मी हरिगिरिसुता शर्वरी इत्यङ्गजातैः शर्वर शर्वरत्यङ्गजाते अंगदेवताः षट्कोणेषु एवं पूजनीय। लक्ष्मी गौरी मनतिशय बीजानि कृत्वा कलायां तां बिंदौ लक्ष्मी गौरी मनसिषय क्लीं बीजं लक्ष्मी श्रीं गौरी ह्रीं एतेषां कलायां मध्ये मध्ये त्रिकोणे वा एतान् कृत्वा बीजत्रयं तां वा बिंदौ तमपि गगने बिंदु बिंदु तां भगवतीं बिंदुस्थाने और तम बिंदुं गगने आकाशे और तम आकाशम सिंदूरवर्णे नियोजयेत्। एवं स्वतात् ये श्रीं बीजम रमा बीजम लक्ष्मी बीजम और काम बीजम और एतेषां मध्ये येषां मध्ये सिन्दूरवर्णम् आकाश हकारः आकाशः सिन्दूरवर्णः रकारः एनं स्थित्वा तस्य तेषु ये नादात्मना सम्पूर्णं भुवनं तन्मयत्वेन व्याप्नोति इति स्मृत्वा इति भावयन् मन्त्री देवान् वश्यान् अपि वितनुते। एवं यदि भावयन् मन्त्रजपः योगिना क्रियते तर्हि सतु मन्त्री देवान् अपि वशं करोति। उत्तम मंत्राधीनस्तु देवता ते देवा ब्राह्मणाधीन तस्मात् ब्राह्मणम् इत्यमी का संग्रह श्लोकः वर्तते। य इमं भजते मनुं मनस्वी विधिना पुनरर्चयेत विधानं स तु सम्यगवाप्य दृष्टभोगान् परः परतस्तत्परमेशमेति धाम। यह एनं त्रिपुटामन्त्रं विधिपूर्वकम् अर्चादि पुरस्सरं पुनरर्चयेत विधानम्। अस्य मंत्रं जब पूर्वं पूजां विधाय मंत्रजपं विधाय पुनः अर्चां कुर्यात् करोति स सम्यक् अवापेश दृष्टभोगान् यद्वा इष्टभोगान् दृष्टभोगान् ऐहिकान् अपि भोगान् प्राप्नोति और परतः परतः तत् परमेशमेति धाम तदनन्तरं परमेश्वरस्य परमं धामम् अपि प्राप्नोति। स हृदय भगवत्यै दान्तरै दान्तरण्यैर्धरारणाः सनिधरशिवा द्विषान्ता ध्रुवाद्या गदितमिति धरायाः मन्त्रमुत्कृष्टधात्री सुत धनधान्यप्राप्तिकीर्तितश्च। का पठन चलति पठ्यते होता वो बहुवी भट्ट जी जी स्वामीचरण ग्रन्थः वर्तते। जी स्वामीचरण वर्तते। लक्ष्मी गौरी मनसि च बीजानि कृत्वा कलायां तां वा बिन्दौ तमपि गगने तच्च सिन्दूरवर्णं स्मृत्वा बुद्ध्वा भुवनमखिलं तन्मयत्वेन मन्त्री देवान् वस्यान्नपि वितरन्ते किं पुनर्मर्त्यजातीम्। न य इमं भजते मनुं मनस्वी विधिना वा पुनरर्चेद्विधानं स तु सम्यग् वाप्य दृष्टभोगान् परतस्तत्परमैशमेति धाम। सदय भगवते दान्तरन्निधरान्ना शनिधर शिवधारणे वेद्युठान्ताभ्यवाद्य कथितमिति धराया मन्त्रमुत्कृष्टधात्रे सुखकुतधनधान्य प्राप्तिरन् कीर्तिदं च अधिशिरतिवराह उक्तच्छन्दो निर्दस्ति देवताधरणी मनुना अमुनैव च पदैः छोडाभिन्नेन निगदितो अङ्गविधिः। एवमेव न्यासादिकं कृत्वा
लोकेश्वरीं विचिन्त्य मन्त्रितमः आदित्य द्वादशलक्षस्य जपः क्रियते पूजां कृत्वा तदनन्तरं जपस्य अनन्तरं पुनः पूजां कृत्वा अत्र लोकपालान्नपि त्रिपुटावरणयन्त्रे इन्द्रादिलोकपालाः अपि योषितभावम् आपन्ना एवमपि केनचित् टीकाकारेण अनुदितम् सौन्दर्यलहरीं यथा आगच्छति पुरारातेरन्तःपुरमसि ततस्त्वच्चरणयोर्सपर्या मर्यादा तरलकरणानां सुलभा तथा एते शश्वत् तथा एते नीता शतमकमुखाद्या दिविशदा तवद्वारोपान्ता स्थितिभिरणिमात्याभिरमर अत्र देवताः अपि अस्य यन्त्रस्य त्रिपुटा यन्त्रस्य परितः देवताः धारिणः सन्ति प्रोक्तं देव्या अभिसुरगणैः पूजनीयं योषितरूपैर्बहिरपि यजेत् लोकपालैस्तदेतत् मित्र मातृकाभिश्च मातरः ब्राह्म्यादिमातृकासु सन्ति एव योषितरूपाः अत एव योषितरूपा इति पदं यदि इन्द्रपालादिषु न युज्यते तर्हि एभ्यः किं स्यात् विरुक्तिदोषः स्यात् अवलोक्यतां श्रीं रमाबीजेपि ईङ्कारः वर्तते हृल्लेखायामपि ईङ्कारः कामबीजेपि ईङ्कारः येषु त्रिपुटायाभ्यन्तरे साधकेन किं करणीयम् अभ्यन्तरे अकाररूप हकारः आकाशः ईङ्कारे प्रविलीनः इति भावेत् तच्च सिन्दूरवर्णे भावेत् और एवं सिन्दूरवर्णम् अपि नादं आकाशे प्रविलीनम् इति भावयेत् एवं कुर्वन् साधकः यदि एवं ध्यायमानः एवं ध्यायन् मन्त्रादिसाधकं कुर्यात् स तु देवानपि वश्यं करोति देवानामपि वश्यं भवति करोति इदानीं धराबीजस्य धरणीबीजस्य उद्धारः क्रियते पृथिव्याः सहृदयभगवत्यै दान्तरण्यै धरार्णाः सणिधर शिवधानी रेद्दिठान्ता ध्रुवाद्य गणितमिति धराया मन्त्रमुत्कृष्टधात्री सुखसुत धनधान्य प्राप्तिदं कीर्तिदष्ट ये पृथिवी लाभस्य धरण्याः लाभार्थं भूमिलाभार्थं भूमेः लाभार्थं ये अस्य मन्त्रस्य उद्धारः क्रियते ध्रुवः भवति प्रणवः ओंकारः और भूमियोगः गलौं बीजं कामयोगः सुतदं श्रीयोगः धनधान्यदं हिरीबीजेन इति भवति तो आदौ प्रणवः तदनन्तरं नमः तदनन्तरं भगवत्यै धरण्यै तदनन्तरं शिवायै धराधारायै और ये ओम नमो भगवत्यै धरण्ये धरणिधरे धारे स्वाहा ये धरा देवी पृथ्वी देव्याः मन्त्रः वर्तते और पृथ्वी वराहस्य ऋषिरपि वराह उक्तश्छन्दो निचिरिद् अस्य निवृदस्य देवता धरणी ये निवृत्त अपि कश्चित् छन्दः भवति निवृत्त छन्दः निचिरिद्व निचिरित् तु गायत्र्या पर्यायः भवति निवृत्त छन्दः वराह ऋषि निवृत्त छन्दः धरणी देवता और अनेन ये मनुना अस्य अंगैः षोडा हृदयादि अंगुल्या कराङ्गन्यासः विधीयते इस प्रकार टीकायां सूक्तं वराह धरणी निवृत्त मुखम धरण्ये हृदये ग्लौंगुह्ये स्वाहा शक्ति पादयो एवं धरायाः ध्यानं मुख्यां भोजे निविष्टा रुणतरणतला श्यामलांगी मनोज्ञा चंचत चांचल्य
चंचत शुकलसित करा प्राप्त नीलोत्पला च रक्ता कल्पाभिरामा मणिमय मुकुटा चित्रवस्त्रा प्रसन्ना दिष्ट्याद विश्वंभरा वह सततमहिवतं वल्लभा कैटभारे कैटभारे विष्णोः पत्नी अस्माकं विश्वंभरा सततम अभिमतं दिष्ट्यात् वितरतु सा कीदृशी मुख्याम्भोजे अम्भोजे कमलदले निविष्टा अरुणचरणतला तस्याः पादाधस्थलम् अरुणवर्णां श्यामलं मलक्तुक इत्यादि उपलेपेन सा रक्तचरणाम्बुजा श्यामलांगी श्यामला मनोज्ञा भगवता वराहस्य मनोवृत्त्यनुसारिणी चंचत शाल्यग्रचुंब शाल्यग्रम शाली इत्यस्य एक बाली इति नामधेयः तं अग्रे हस्तेन धारयति प्राप्त नीलोत्पला एकेन शाल्यग्रम अपरेण नीलकमलं रक्ता कल्पाभिरामा मणिमय मुकुटा चित्रवस्त्रा प्रसन्ना दिष्ट्याद विश्वंभरा वह विश्वंभरा विश्वंभरा वह अभिमतं दिष्ट्या एवं धरणी ओम नमः ओम नमः भगवती धरण्ये धरणिधरे धारे स्वाहा अस्य धरण्याः मंत्रम एवं विधा भवति जपहवनादिभिः लक्षायता पठ्यताम् जी लक्षायता शतदशांकहुतावकाना प्रोक्ता धरा हृदय मंत्र जप क्रिया सर्पस्मिता विमलेन पयोन्दकाख्या होमे विधि सकल सिद्धिकरा किलायम पीठे विष्णु पूजयेत् पूर्वम अंगैर्भुवन्यम प्राण संदिष्ट भूतै शांत्यातिभि शक्तिभि सा कामाष्टा पालैः पृथिवीं संयतात्मोपचारैः लक्षायता च शतशांश हुतावसाना एक लक्ष परिमितम एक लक्ष जपम विधाय और दुग्ध इत्यादि भी दुग्ध भक्त घृत इति हविष्यानेन एक सहस्र दश सहस्र आहुतयः दातव्या और अनेन यदि मंत्रः सिद्ध्यति ओम नमः भगवत्यै धरण्ये धराधरायै धारायै स्वाहा नमः धरणिधरे धारे स्वाहा ओम नमो भगवती धरणिधरे धारे स्वाहा अनेन पृथिव्याः मन्त्रेण सर्वविधा सिद्धयः प्राप्यन्ते अस्य मन्त्रस्य जपविधानं विष्णोः पीठं पूजयेत् पीठे विष्णुं पूजयेत् अद्भिः भुवन्नामप्राणसंज्ञैश्च भूतैः अष्टदलं विधाय तस्य उपरि विष्णोः प्रथमावरणे विष्णोः पूर्वोक्त धरा ओम नमो भगवती नमः भगवती इत्यादि अंगस्य मंत्रेभ्यः षडंगन्यासान् विधाय तदनन्तरं भौम्यात्मने अग्न्यात्मने अवात्मने प्राणात्मने इति तेभ्यः आहुतयः दीयन्ते हवनद्रव्याणि तत्फलानि च पुष्पैः प्रियङ्गोर्मधुरत्रयाक्तैः नीलोत्पलैर्वापि तथारुणैस्तैः सहस्रमानं पर्युक्तस्यात् गौर्गौमती शस्यकुला च विष्णोः पूजनं कृत्वा और शान्ता इत्यादि शक्तिः तत्र भवति शक्तयः निवृत्तिः प्रतिष्ठा विद्या शान्तिः चत्वारः येषां मन्त्रेभ्यः अष्टदलेषु इंद्रादि लोकपालानां वज्रादि आयुधानां पूजनं विधाय और हवन एभ्यः इति भवति भगवत्याः आवरणपूजनम् हवनद्रव्याणि तत्फलानि च पुष्पैः प्रियङ्गोर्मदरत्रयान्तिर्नीलोत्पलैर्वापि तथारुणैस्ते सहस्रमानं प्रतियुवतः स्यात् गौरगौमती शस्यकुला प्रियङ्गुपुष्पैः प्रियङ्गुः प्रियङ्गुः भवति उदयी इति पदवाच्यं प्रियङ्गुः
श्यामनीलवर्णपुष्पाणि भवन्ति। प्रियङ्गुपुष्पैः नीलोत्पलैः वा तत्र यतो हि अत्र नीलकमलं श्वेतकमलं वा तत्र विवक्षा वर्तते। अपि च अरुणैः तैः सहस्रमानं प्रतियुगपदः गोमती शस्यकुला गौ तस्य बहुभूमिलाभं करोति, बहुपतिर्भवति। किञ्जरां प्रसुलशालिमञ्जरीं यो जुहोति मधुरत्रयोक्षितां नित्यशः शतमधास्ति मण्डला हस्तगा भवति विस्तृता मयि। मधुरत्रिमधुरेण यः प्रसुलशालुमञ्जरीम् एकशतवारं शालिमञ्जरीं शाली धान्यस्य मञ्जरीम् एकशतवारं भगवत्याः मन्त्रेण जुहोति तस्य स बहु तस्य स आगरां भूमिं प्राप्नोति, भूस्वामित्वं तस्य भवति। विस्तृतां महीं प्राप्नोति। अधराणां धराप्राप्तियोगः। अधरा भवन्ति यस्य भूमिर्नास्ति। अधराणां भूमिप्राप्तियोगः भृगोस्तुवारे निजमाध्यमो वृद्धो मृत् विलोडिताम्बः परिपक्वमन्द वयोघृताक्तः जुयात् सहस्रं दुग्धेन वान्येन दिनावतारे। शुक्रवासरे भृगुवासरः शुक्रवासरे दिनावतारे श्वः भवति कल्य एव दधि घृतं घृतेन अभ्यगतं निजसाध्य भूमृद्भिः यां भूमिम् अधिगन्तुमिच्छति तस्याः यां भूमिं प्राप्तुमिच्छति तस्य मृद्भिः मृत्तिकया आलोडितेन भूमृद्भिः आलोडिताम्बः जलं परिपक्वं मन्दः दुग्धेन अन्नेन वा 1,000 होमं कुर्यात्। भृगुवासरे हवनद्रव्येण यद्वा यां भूमिम् इच्छति प्राप्तुम् इच्छति तस्मात् तस्य भूमि तस्य मृत्तिकाम् आदाय तं जले प्रविलाप्य आलोड्य तस्मिन् तण्डुलान् निक्षिप्य तस्य भक्तं निर्माय तस्मिन् घृतं दुग्धं वा दत्वा तेन होमे कृते सति तेन यदि होमः क्रियते चेत् स साधकः अनुरूपां भूमिं प्राप्नोति। संक्षेपतो हृदयमन्त्रविधिर्धया धराया प्रोक्तो हिताय जगतां क्षमाणाम् एनं भजन्निति धरा कमला समृद्धः। एनं भजन्निति धरा कमला समृद्धः यादत्र सिद्धिमपरत्र परां प्रयात्। एवं भजन धरा कमला समृद्धः धराया भूमिम् अपि प्राप्नोति लक्ष्मीमपि प्राप्नोति समृद्धः अपि भवति। तेन अत्र सिद्धिं सम्प्राप्य सा अपरत्र अर्थात् इतः अन्ते सर्वान्ते इतः इहलोके सुखं भुक्त्वा अन्ते चापि परां गतिं प्राप्नोति। अथ पुरुषार्थचतुष्टय सिद्धिकरी मंत्रजापनिरतानां त्वरिताख्येयं विद्या निगद्यते जपहुतार्चन विधिः। त्वरिता विद्या इदानीं वर्तते किञ्चित् भेदः अस्माकं त्वरिता अस्मिन् त्वरिता मन्त्रे च किञ्चिदेव भेदः वर्तते। पठ्यतां जी पंडित जी। जी स्वामी करो। अनया त्वरिता विद्यायाः एवं वृत्तान्तं वर्तते। यदानीं अर्जुनः भगवतः शिवस्य सकाशात् गाण्डीवं प्राप्तुं तपश्चरति स्म तदानीं तस्य भगवान् शिवः शबररूपेण तत्र प्राप्तः मल्लिकार्जुने। उभयोः महत्युद्धे युद्धः जातः। तेन अर्जुनेन भगवान् शिवः युद्धे परितोषितः। यदानीं परितुष्टः
सशवर रूप धारिणः धारी शिवः शबरी रूपं रूपधारिण्याः भगवत्या त्वरितया समेतः आसीत् तया तया तस्य कृपया अर्जुनेन भगवतः परमेश्वरस्य कृपा प्राप्ता गाण्डीवं च प्राप्त अतएव अस्य मन्त्रस्य त्वरिता मन्त्रस्य ऋषिः सौरिः अर्जुनः ऋषिः मन्यते पठ्यताम् एनं भजन्निति धरा कमला मस समृद्धः अत्र अथ पुरुषार्थ चतुष्टय सिद्धिकरी मंत्र जाप निरतानां त्वरिताख्येयं विद्या निगद्यते जपौतार्चन विधिः अत्र ये अन्यत्र स्वातन्त्र्येण त्वरितायाः न भवति किन्तु अन्यत्र देव्याः ऋल्लेखा त्रिपुटा रमा लक्ष्मी इत्यादि बीजेषु यः निरतः प्रत्यहं येषु येषां जपादौ निरतः तस्य कृते त्वरिता विद्यायाः विधानं वर्तते त्वरिताख्येयं विद्या निगद्यते जपहुतार्चन विधिः भक्तियुतानां परया सिद्धिकरी वा इति मंत्राणां तो भक्तियुतानां त्वरा नाम झटिति शीघ्रं क्षिप्रमेव सिद्धिं प्रयच्छति अत एव सा त्वरा त्वरिता इति पदवाच्या उच्यते मंत्रिणां सततं दिव्यास्तु दिव्याः त्वरिताख्याः स्यात् चरितं क्षीण क्षीणग्रहादि हरणतया भगवत्या त्वरितं झटिति एव क्षीणग्रह ये गृहबाधा बाधां यैः बाधा क्रियते तेषां ग्रहाणां हरणात् भगवत्या नाम त्वरिता इति प्रसिद्धम् वरमर्ध्ये तदन्तः शिवयुक् इदानीम् अस्य ये मन्त्रस्य उद्धारः क्रियते वरमर्ध्ये च वरमर्ध्ये च तदन्त्या शिवयुक्तरमाङ्गादिसार्गिलवम् अन्त्यास्यो तयोनीयः सतारो मरुदसार्णयुतः वर्मः होम होम इति बीजस्य वर्म इति नाम भवति वरमध्ये वरमर्घ्ये च तदन्तः तदनन्तरं शिवयुक् अकारः रिद्धि खकारः ए एकारः और चकारः तदनन्तरं छकारः वरमर्घ्ये च तदन्त्यः शिवयुक् होम खे चच्छे तदन्त्यः छकारः शिव एव एकारः चरमः क्षकारः चक्षे स्त्री अंगना स्त्री सार्घी लवोद्युः हूं बीजं माया बीजं प्रयोजयेत मंत्री माया तदनन्तरं पुनः ह्रीं इति कुंडलिनी बीजं माया प्रयोगते ह्रीं इति कुंडलिनी बीजं एवं अस्य अर्थः ह्रीं मुखे चिच्छे क्षास्त्रीं ओं क्षेम फट् इति क्षे फट् अत्र क्षेम केषाञ्चित् अनुस्वारः केषाञ्चित् मते अनुस्वारं नास्ति अत्र तु एकस्मिन् पाठे अनुस्वारः दत्तम् एकस्मिन् पुस्तके अपरे अनुस्वारः न दत्तम् तो ये गुरोः सकाशात् एव मन्त्रस्य ग्रहणं क्रियते पुस्तकादिभ्यः नहीं तारान्ते अस्त्रादौ अपि मायाबीजं प्रयोजयेत् मन्त्री तेन एकाङ्क्षितसिद्धिर्भूयात् चिरेण मन्त्रविदाम् तो अत्र आदौ ताराबीजम् आदौ रिल्लेखा तार तदनन्तरं हुंखे चिच्छेक्षा श्री हुंक्षें तदनन्तरं ह्रीं फट् इति मन्त्रः ये द्वादशाक्षरमन्त्रः भवति तो मन्ये एकः मन्त्रः केवलं हुंखे चिच्छेक्षा श्री हुं क्षे फट् एवम् एकः मन्त्रः भवति अपरा द्वादशाक्षरः मन्त्रः द्वितीयः भवति कूर्मादिभ्यां ज्ञात्वा द्वाभ्यामपि पूर्वहीनाभ्यां कूर्मासनं तस्य शारदातिलके अधीतम् अस्माभिः कूर्मपृष्ठं यत्र पुरस्चरणं क्रियते तस्मिन् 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 प्रकोष्ठे
कूर्मयन्त्रं लिखित्वा तस्य कूर्मस्य मन्त्रस्य प्रथमाक्षरस्य यथा ये अत्र प्रथमाक्षरः हकारः वर्तते ओम् और साधकस्य प्रथममन्त्रं गणयित्वा तस्य स्थानं कूर्मस्य स्थानं संशोध्य यदि शिरसि भवति तर्हि आसन्नसिद्धिः उच्चे सिद्धिर्न भवति दक्षो अत्र पादयोः साध्यसिद्ध सिद्ध सुसिद्ध इत्यादि अरि इत्यादि संज्ञां ज्ञात्वा पुरस्चरणम् आरभेत् दिव्या स्तरिताख्या स्यात् त्वरितं क्षीरग्रहादयश्च कूर्मादिभ्यां द्वाभ्यामपि पूर्वहीनाभ्यां कुर्यात् सप्तभिरणैरङ्गानि च तत्क्रमेण मन्त्रज्ञः अत्र कूर्मादिभ्यः मन्त्रज्ञः अङ्गेषु मायादीर्घयुक्तः उपरितनमायां विना सप्तभिरक्षैः अंगमंत्र उपरितनमात्रा हृल्लेखा व्यतिरिक्तं सर्वज्ञादि संयोगः हृल्लेखा व्यतिरिक्तं खे हुंखे चिच्चेक् शास्त्री हुंक्षेट् इति इत्यादिभिः षडङ्गन्यासं कुर्यात् अत्र शक्तिबीजेन सार्धं सामान्यपटलोक्ता न्यासा कर्तव्य अर्जुन विराट परिता हरिष्यादयः अर्जुन ऋषिः विराट छन्दः परिता परिता देवता एवं संस्मरण मंत्र जपः कुर्यात् मंत्र जपं कुर्यात् कालिक गलहिन्नाभिक गुह्योरुषुजानो हृद्जङ्गयो पादयो देहन्यासं कुर्यान् मंत्रेण व्यापकं समर्पेण कालिक अर्थात शिरः अलिक का शिरः अलिकः कंठः हृदय नाभि लिंग उरु जानु जंगा चरणेषु द्वादशाक्षरेण व्यापकन्यासं कुर्यात् भगवत्याः ध्यानं किं श्यामलतलु मरुणपङ्कजचलनतलां वृषल मंजीरां पर्णांशुकपरिधानां वैश्याहि दन्दमेखला कलितां श्यामलतनु श्यामवर्ण अरुणपंकज चरणतलां वृषल नागमंजीरां वृषल अर्थात ये शूद्रवर्णा नागाः नागेषु अपि वर्णाः भवन्ति ब्राह्मण क्षत्रिय वैश्य शूद्राः तो शूद्रवर्णनागेभ्यः यस्याः कटिप्रान्ते यस्याः शूद्रवर्णनागाः उपनिबद्धाः तादृशी सुकोमल वस्त्राणि ये कोमल किसलयैः पर्णादीनां निर्मितं वस्त्रं धारयति वैश्या ही द्वन्द्वमेखला कलिता तो वैश्य तक्षक महापद्म कर्कोटक पद्म इति अनयोः करधनी और तक्षक महापद्म इति नागयोः मेखलां धारयन्तीं भगवतीं ध्यायेत् तनुमध्यनतां पृथुलस्तनयुगलां करविराजत अवयवर्करां शिखिपिच्छानालवलयां गुंजा फलगुणितभूषितारुणिकां नृपफणिकृतकेयूरां तां गलबिलसदविविधमणियुक्ता वर्णां द्विजनागविहितकुण्डलमण्डितगण्डद्वयी मुकुरशोभा भगवत्याः मध्यभागः सूक्ष्मं वर्तते स्तनयुगलं पृथुलं वर्तते हस्ताभ्यां यद्वा हस्तेभ्यः वर अभय शिखिपिच्छ नाल गुंजाफल गुणित या फलं भवति कौड़ी इत्यस्य माला और गुणित भूषितारुणां गुंजाफलेभ्यः भूषिता अरुणवर्णां नृपफणीकृत नागराज इति ब्राह्मण नृप क्षत्रिय नृपराज नृपफणिनः सन्ति वासुकी शङ्खबालाभ्यां निर्मितं केयूरं धारयति और गलबिलसद् विविधमणियुक्ताभ्यां द्विजनागविहितकुण्डलमण्डितगण्डद्वयी मुकुरशोभां तां
कंठे आभूषणं धारयति ब्राह्मणवर्ण अनन्तकुलिकैक्येभ्यः रचिते कुण्डले कर्णयोः धारयति दर्पणसमान अतीव देदीप्यमान कपोलवतीं भगवतीं त्वरितां ध्यायेत् शोणतराधरपल्लव विद्रुम मणिभास्वरा प्रसन्ना अतीव शोणवर्ण अधरपल्लवं विद्रुममणि भास्वरां प्रसन्नां भगवतीं पूर्णशशिबिम्बवदनाम् अरुणायतलोचनत्रयी लोचनत्रयी नलिनां लोचनत्रय अर्थात त्रिनेत्रयुता भगवती भगवतीं ध्यायन् मन्त्रजपादिकं कुर्यात् कुञ्चितकुन्तलविलसतमुकुटा घटिता अहिवैरिपच्युतां कै अहिवैरी मयूरः तस्य पिच्चयुतां कुन्तलम् अर्थात ये अस्य उपरि जूडा इति पदवाच्यं चूडा तत्र अहिपिच्छं धारयति कैरातीं किरातवर्णा वर्णा किरातिनी किरातरूपेण अत्र भगवत्याः ध्यानं भवति वनकुसुमोज्ज्वलां मनोद्भवे कुसुदैः अतीव उज्ज्वला शोभायमाना मयूरादपत्रनिकेतां मयूरेण निर्मितेन आदपत्रेण ये छत्री इत्यस्य अधस्तले उपासीनां सुरुचिसिंहासनगां रुचिरम् अतीव मनोहरे सिंहासने उपविष्टा विभ्रमसमुदाय मंदिरां तरुणीं विभ्रमसमुदाय मंदिरां विभ्रम समुदाय मंदिरां अर्थात येषां मंडले अतीव शोभायमानां येषां समुदाय मध्यस्थे इंदिरां भगवतीं तरुणीं तरुणाकृतिं देवीं ध्यायेत् तामेनां तरिताख्यां ईदृशीं भगवतीं तरितां ध्यात्वा जप अर्चना होमादिकं कुर्यात् कथं होमं कुर्यात् अग्रे पठ्यताम् जी स्वामी चरण। अवाप्य कुंचित कुंतल विलसन मुकुटा घटिता हिवैरिपुच्छ्रितां कैनारी ये कौन है? सोमतराधर पल्लव सोम द्वात्रिंशत्तमः श्लोकः अष्टनै दीपां प्राप्य गुरोरथ लक्ष्यम् दीप्तां प्राप्ति गुरोरथलक्ष्यं जप्याद्दशांशकं धूयात् बिल्वसमिद्धिस्त्रे मधुरसत्ताभिः साधका सुसंगितभिः अष्टहरिविधृतसिंहासने समावाह्य सरहये देवीं अङ्गैः सह प्रणीतां गायत्रीं पूजये दिशां क्रमतः। आदौ गुरुणा दीक्षा प्राप्यते दीक्षां विना अस्य जपः निषिद्धः गुरोः दीक्षां प्राप्य लक्ष्यं जप्यात् दशांशकं जुह्यात् एकलक्ष्य अस्य जपं कुर्यात् त्वरितामन्त्रस्य तद्दशांशं हवनं कुर्यात् बेल्यवृक्षस्य समिधिभिः त्रिमधुरेण अर्थात मधु गुड़ नारिकेल इत्यादिभिः संपृक्तम इत्यादिभिः अभ्यक्तम सिक्तम समिध समिधा सिक्ता समिधा 1,00,000 परिमिता जुह्यात् साधकः सुसंयतः धी एकाग्रचित्तेन स्थिरबुद्धिमान् भूत्वा होमं कुर्यात् अष्टहरिविकृतसिंहासने अष्टहरिः अत्र नागस्य यद्वा सिंहानाम् अष्टहरिः इति सिंहाष्टकैः अष्टसिंहभिः सिंहैः भगवत्याः सिंहासनं धार्यते तस्य उपरि दिव्याः आवाहनं कृत्वा तस्य उपरि सरोजम् अष्टसिंहाः तत्र अष्टसिंहाः दिक्षु विदिक्षु च येषां मुखानि सन्ति येषां मध्ये एकं कमलपुष्पं वर्तते तस्मिन् भगवत्या आवाहनं कृत्वा अङ्गैः सह प्रणीताम् गायत्रीं पूजयेत् तत्र गायत्री भगवती अत्र गायत्री एकत्वरिता गायत्री अपरा भवति ब्रह्मगायत्री वा अपरा भवति किन्तु अत्र गायत्री इति सामान्यात् गायत्र्याः
पूजनं कुर्यात्। ओंकाराख्या खेचरिचंडे सच्छेदनी च क्षपणी भूयस्त्रिया वया रंकारी क्षेमकारिका सश्री बीजा दलाग्रेषु लोकेशायुध भूषितान्विता अग्रे फटकारी तदबाह्ये सशरधारिणी शरा च पूज्या। एवं विधम यंत्रम निर्माय अस्य यंत्रस्य अष्टदिक्षु ये देवी दिव्यः श्रीपुरोगम सर्वादो ओंकारी खेजरी चंडा छेदिनी क्षपणी स्त्रिया ओंकारी क्षेमकारी एतेषाम् अष्टदेवता एतासाम् अष्टदेवतानां पूजनं विधाय तदनन्तरं स्त्रिया वया स्त्री ओंकारी क्षेमकारी इत्यादीनां पूजनं क्रियते। श्रीबीजा लोकेशायुध भूषान्विता धराग्रेषु फटकारी चापग्रे शरा सशरधारिणी तथा बाह्य। तो एवं ये भवति मध्ये दिव्याः बीजं लिखित्वा अष्टदलेषु ओंकारी हुंखे चेक्षा श्री हुंशिंगे इत्यादीनाम् अत्र इंद्रादि दिक्पालानाम् येषां बहिः इंद्रादि दिक्पालानाम् आयुधानां पूजनं कुर्यात्। भूयस्त्रिया वया ओंकारी क्षेमकारिका पूजा तदनन्तरं पुनः ओंकारी क्षेमकारिका इति देवीनां पूजनं कुर्यात्। द्वे सस्री बीजा लोकेशायुध भूषान्विता धराग्रेषु फटकारी जागरे सशरशिका तद्बाह्ये सवर्ण वेत्रवश्यो द्वास्ते पूज्ये पुनर्जयादि विजये कृष्णो भरवरकेशो लघुधरः किंकरश्च तत्पुरतः अरुणचंदन कुसुमैर्नवजपैरपि धूपदीप प्रवरैश्च नित्यगीतैः समर्जे भक्तिभरा वनम्रतनु भक्ति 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 भाव भी नम्रतनु भूत्वा नृत्यगीत धूपदीप नैवेद्यादिभिः रक्तचंदनेन कुसुमैः अर्थात वनजैरपि वनजैः ये अरण्यादिषु उत्पन्नेभ्यः पुष्पेभ्यः भगवत्याः अर्चनं कुर्यात्। और भगवत्या पुरतः कृष्णवर्णः भरवरकेशः लघुधरः किंकरः भगवत्या पुरतः भवति तस्यापि पूजनादिकं कुर्यात्। जप हुत पूजा भेदेरिति सिद्धे मंत्र जापिनो मंत्री नारी नर नरपतया कुर्वन्ति सदा नमस्कृत्यामस्। जप हुत होम पूजा इत्यादि भी यदानीं मंत्रः सिद्ध्यति तदानीं सर्वेपि अस्य पुरतः मंत्रसिद्धस्य पुरतः नरनारी नरपतयः राजानयः अपि सर्वेपि तस्मै नमस्कुर्वन्ति। विद्याधर्यः यक्षाः सिद्ध चारणा प्रमदा सर्वेपि एनं मंत्र साधकं यद्वा मंत्रसिद्धं नमस्कुर्वन्ति। अप्सरसाः विशिष्टा साधकशक्तेन चेतसा कुलिताः मनशर विफलिताङ्ग्यो रोमांचितगात वज्रवल्लरी ललिता। तो अप्सराः अपि तस्य साधकं अनुगच्छन्ति साधकम् अनुधावन्ति और घन घरम बिंदु मौक्तिक विलसत कुंड कुचकुंड मंडलच्युतयः ईदृश्यः अतीव शोभायमाना अप्सरसः भगवत्या त्वरिताम्बिकायाः साधकम् अनुधावन् घन घरम बिंदु मौक्तिक विलसत कुचकुंडल युग्म मंडलद्वयः विस्पष्ट जघन वक्षोरु हृदोर्मूलाः प्रस्तरत् पदन्यासा मुकुलित सरोजन नयनाः प्रस्पंदित दशन वसन संभिन्ना लतमानांशुकचिकुरा मद विवशमस्खलित मंद भाषण्य। एवं विधाः अप्सरसाः और अन्यापि लौकिक्यः योगिन्यः त्वरिता मनोः उपासकस्य उपासके अनुरक्ता भवन्ति। मृदुतल मस्तक विरचित नत्यंजलयः प्रसाद कांक्षिण्यः ईक्षस्व देहि वाचं परिरंभणं परमसौख्यमस्माकं ये हि सुरोद्यानादिषु रंस्यामास्वित्तया निरातंकम् इत्यादिवादिभिः प्रलोभ्यमानो यदा न विक्रियते बहुभिः योषित अप्सरादिभ्यः
अस्य त्वरिता मन्त्रस्य साधकस्य हृदये यदानीं विक्रिया नायाति न भवति तदैव वाञ्छितमखिलं तस्मै ददाति सा देवी तदैव तस्मै अखिलं वाञ्छितं प्रयच्छति। वो यदि योषितादिषु एव रिरंसति तर्हि तावदैकफलं प्राप्नोति। योनिं कुण्डस्यान्तः प्रकल्प्य कुण्डं निर्माय तस्याभ्यन्तरे त्रिकोणं परिकल्प्य तस्मिन् अग्नेः समाधानं कृत्वा पूर्वविधिना पूजनं विधाय जुहुयात् सर्वार्थसिद्धये मन्त्री सर्वेषां सर्वार्थसिद्ध्यर्थं मन्त्री तत्र होमादिकं कुर्यात्। तत्र सामग्री किं स्यात्? इक्षुशकलैः इक्षुखण्डैः समृद्धे यदि समृद्धिकामः स्यात् तर्हि इक्षुखण्डेभ्यः होमं कुर्यात्। यदि आयुष्यकामः दुर्वाभिः हुनेत, यदि श्रियःकामः तर्हि धान्येन होमं कुर्यात्। धान्याय यवैः पुष्ट्यै यवैः पुष्ट्य धान्याय धान्यकामी स्यात् तर्हि यवेभ्यः होमं कुर्यात्। पुष्टिकामी गोधूमेन और ऋद्धै गोधूमैः और ऋद्धिकामी तिलैः जुह्यात्। जम्बूभिः स्वर्णाप्तैः राजीभिः शत्रुशान्त्यर्थे स्वर्णाप्त्यै स्वर्णं यः स्वर्णम् इच्छति स्वर्णकामी सा जम्बूभिः जम्बू इति जम्बूभिः स्वर्णाप्तैः जम्बू नाम ये जामुनवादेश भाषायां भवति। जामुन जामुन नहीं जम्बूभिः स्वर्णाप्ते सुवर्णकामी जामुन इति फलेन होमं कुर्यात्। शत्रुशान्त्यर्थे राजीभिः शत्रुशान्त्यर्थं राजी राई राजी इति राई इति देशभाषायां शत्रुशान्त्यर्थं राई इत्यनेन होमं कुर्यात्। अक्षतैः अक्षयसिद्धिकाम कामनया अक्षयसिद्ध्यैः बकुलैः मौलिश्री इत्यनेन होमं कुर्यात्। कीर्त्यर्थं कुमुदैः ये कुमुदकलिका भवति चंपा इत्यनेन महोदयाय अर्णोत्पले रक्त कमलेन पुष्ट्यर्थम और माधुकजैः इष्टं मधुकजं महुआ इत्यनेन इष्टसिद्ध्यर्थम अशोकवृक्षेण अशोकफलेन वा पुत्रप्राप्त्यर्थम और पाटल इति गुलाब इति देशभाषायां भवति। पाटल इत्यनेन होम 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 होमे होमेन योषितादीनां प्राप्तिर्भवति। निम्बवृक्षस्य निम्बफलेन विद्वेषणं भवति। नीलोत्पले नीलकमलेन तोषणं भवति और चंपकेन कनकसिद्ध्यै सुवर्णादिप्राप्त्यर्थं पद्मेन होमं कुर्यात्। सह किंशुकैश्च सर्वोपद्रव सह किंशुकानां सह किंशुकः सह किंशुकः सह किंशुकैश्च सर्वोपद्रव शान्त्यै उपद्रवाणां शान्त्यर्थं किंशुक अत्र किंशुक इत्यस्य अर्थः पलाशेन इति लिखितं। पलाशेभ्यः सर्वोपद्रव शान्त्यर्थं साधकः जुह्यात् होमं कुर्यात्। तत्र ह्रीं नमो नित्ये स्वाहा इति नित्यः त्वरितामन्त्रस्य दशाङ्गकः प्रोक्तम्। पुतसंख्या साहस्री त्रियुता वाधा युतान्तिकी भवति यावत् संख्यो होमस्तावत् मंत्रिणा मंत्रः। तो हुत संख्या साहस्री त्रियुता अथ अयुतान्तिको भवति। ये होम संख्यायाः तत्र जप संख्यायाः
दशांशः साहस्री त्रियुता त्रिसहस्र तस्य होमः भवति 1,00,000 जवस्य मनुमन्त्रितेश्च वारिभिः आसीकः मनुना त्वरितामन्त्रेण अभिमन्त्रितेन जलेन अभिषेकः भवेत् क्षीरशान्ति कृत भवति तेन क्षीरशान्तिः अर्थात् उपद्रवाणां शान्त्यर्थं अनेन अभिमन्त्रितेन जलेन अभिषेकं कुर्यात् आत्मनः कुर्यात् अन्येषां वा कुर्यात् तज्जप्त यष्टिघातो मन्त्रितचुलुकोदयात् चुलुका तिष्ठ तथा तत्कर्णरन्ध्रजपात् सद्यो नश्युरविष ग्रहादिरुजा तो यष्टिना यष्टि इति लाठी इति पदवाच्यम् अनेन चक्षुषस्त्रे ओंक्षेङ्गपठनि त्वरिता इति मन्त्रेण अभिमन्त्रितेन यष्टिना यदि रोगी यदि रोगिणं साधकः हन्यात् तेन तस्य तत्क्षणात् क्षीणा शान्तिः उपद्रवस्य शान्तिर्भवति और यदि एक चुलिका परिमितं मन्त्रेण अभिमन्त्र्य जलम एक चुलका मात्रं जपं तस्मै दद्यात् ग्रहग्रस्तं तस्य तदानीमेव आहति तस्य ये क्षीरशान्ति इत्यादीनाम् अशान्तिः नश्यति तत्कर्णरन्ध्रजापात् तद्य सद्यो नश्युर्विषादि विषग्रहादिरुजः तस्य रोगिणः यद्वा शिष्ट्यस्य कर्णरन्ध्रे अस्ति जपात् विषग्रह इत्यादि रोगाणां नाशः भवति तद् यन्त्रस्थापनमपि विषभूतादि प्रशान्तिकृतप्रोक्तम् आख्यां मध्ये सतारे मनुमतशतसन् युगविंशत्पुटेषु प्रदक्षिण्येन शर्वाधिकमनुविलगे द्वादशावृत्तिमन्त्री विंशद् बिन्द्वाष्टशूला कलितविरचितं यन्त्रमेतत्सुजप्तं बुद्धं क्षयग्रहादिं हरदिविजयलक्ष्मीपदं कीदश्च आख्यां मध्या गतानले प्रयोगान्तरं वर्तते ये त्वरिता मंत्रस्य अभिमन्त्रजलेन अभिषेचनेन और एक क्रीड़ा इत्यादि ज्वरबाधा नश्यति योगी रोगिणः कर्णे अस्य मन्त्रस्य जपेन विषबाधा नश्यति अस्य मंत्र यन्त्रनिर्माणविधिः इदानीं वर्तते 12 रेखात्मकं त्वरिता यन्त्रं वर्तते ये अस्मिन् एकैकस्मिन् कोष्ठे मन्त्रस्य एकैकः ये वर्णः लिख्यते अस्य मन्त्रेण आख्यां मध्ये सतारे मनुमथशतविंशति विंशत्पुटेषु अत्र शतसंयुक्त विंशति एक विंशतिपुटेषु विंशतिकोष्ठेषु प्रादक्षिण्येन ये शर्वादिकं मनो अर्थात् हुङ्के चक्षे इत्यादि मन्त्रं लिखित्वा दशावृत्तिं लिखित्वा अस्य बिन्द्वाष्टकं कोष्टकानाम् उपरि शूलान् निर्माय बिन्द्वाष्टशूला कलितविरचितं यन्त्रमेतत् सुजम् एवं यन्त्रं भवति यत् मया इदानीं दर्शितं बद्धं क्षीरग्रहार्थिम् अस्य मन्त्रः यदि क्षीरबाधा इत्यादिभिः बाधया ग्रस्तः यदि धारयेत तस्य क्षीरबाधा ज्वरबाधा नश्यति विजयलक्ष्मी अपि प्राप्यते कीर्तिश्च लोके प्रसरति आख्यां मध्यगतानले लिखतु दिक् अंकिष्वतस्योः स ह्रूं क्षूं श्रूङ्करणादिषष्टिपदके शैवादिकाले मनु नैरीत्यादिषु तथा क्रमाद्वयमथ बाह्ये नलेनावृतं प्रोक्तं निग्रहचक्रमन्तकपुरप्राप्तिप्रदं वैरिण तो इदानीम् अनुग्रहयन्त्रः आसीत् भगवत्याः एतत् कोष्ठात्मकं ये मन्त्र यत् अस्माभिः इदानीं पुस्तके अवलोकितम् अपरः शत्रुनिग्रहः एकः मन्त्रः वर्तते कालीमारमालीका लीनमोक्षक्षमोनलि अस्य मन्त्रस्य यन्त्र अस्य चक्र इत्यादीनां विचारः श्वः करिष्यामः ओं नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओं नमः शिवाय सततं पंचकृत्यविदायिने चिदानन्दघनस्वात्मा परमार्थावकाश
नारायण प्रणम्यन्ते स्वामीचरण नारायण प्रणम्यन्ते स्वामी Naman प्रणम्यन्ते स्वामीचरण